प्रविश्यतु महारण्यम् दण्डकारण्यमात्मवान् रामो ददर्श श्री गुरुभ्यो नमः। श्री सीतारामचन्द्राभ्यां नमः। संस्कृतभारत्याः गृहे गृहे रामायणम् इत्यस्मिन् प्रकल्पे अत्यन्तं प्रीत्या श्रद्धया च रामायणपारायणं प्रत्यहं कुर्वतां भवतां समेषां कृते वयं पुनः अभिनन्दनं समर्पयामः। संस्कृतभारत्याः अस्मिन् प्रकल्पे एतावता पारायणे बालकाण्डस्य पारायणं सुसम्पन्नम्, अयोध्याकाण्डस्य पारायणं सुसम्पन्नम्। आहत्य रामलक्ष्मणयोः भरतशत्रुघ्नयोश्च जन्म, ततः अनन्तरं तेषां विद्याभ्यासः, अनन्तरं विश्वामित्रेण सह गमनम्, एतत् सर्वमपि अस्माभिः बालकाण्डे परिशीलितम्, आस्वादितं। ततः परम् अग्रे च सीताकल्याणान्तं यावत् बालकाण्डम् अस्माभिः तत्र आस्वादितमेव। ततः परम् अयोध्याकाण्डे अस्माभिः अत्यन्तं दशरथस्य पुत्रव्यामोहः, एवमेव पितृवाक्यपरिपालनमिति रामस्य अत्यन्तं निश्चयः इति स्यात्, अथवा रामम् अनुगमनमेव मम जीवनस्य धर्मः इति सीतायाः दृष्ट्या स्यात्। एतत् सर्वमपि अस्माभिः दृष्टम्। एवं तत्र भरतस्य च अत्यन्तं स्पष्टतया मया तावत् धर्मः एव पालनीयः, श्रीरामचन्द्रेणैव राज्यम् अत्र अनुशासनीयमिति या मतिः आसीत् सा तु साम्प्रतमपि लोकसम्मता, किञ्च लोकनमनीया मतिः आसीत्। एतत् सर्वम् अस्माभिः दृष्टम्। अन्ततो गत्वा रामलक्ष्मणाभ्यां ससीताभ्यां वनं प्रति आगतम्। इदानीं वयम् अरण्यकाण्डे प्रवेशं कुर्वन्तः स्मः। तत्र अरण्यकाण्डे विशेषो नाम एवं भवति, पूर्णतः अरण्यकाण्डे रामलक्ष्मणयोः एवं सीतायाश्च सर्वात्मना परिस्थितिः, 10 वर्षाणि यावत् अरण्यकाण्डे या स्थितिरासीत् तत्सर्वं वयम् अरण्यकाण्डे अत्र वाल्मीकिसृष्टे अरण्यकाण्डे द्रष्टुं शक्नुमः। प्रथमतः वयं पश्यामः चेत् विराधतः आरभ्य पम्पासरोवरे शबर्यन्तं यावत् तत्र बहूनि पात्राणि अरण्यकाण्डे आयान्ति। राक्षसपात्राणि, वानरपात्राणि वा अथवा ऋषिपात्राणि, एवं तपस्विनां पात्राणि, बहुविधानि तत्र पात्राणि रामजीवने अनुगतानि भवन्ति। तेषां पात्राणां वैशिष्ट्यं, तत्र जन्तुरूपेण जटायुषः पात्रं स्यात्, अथवा राक्षसरूपेण मारीचस्य पात्रमिति स्यात्, अथवा राक्षसरूपेण कबन्धस्य वा अथवा विराधस्य वा पात्रं स्यात्। एतानि सर्वाणि अपि पात्राणि अत्यन्तं विशिष्टानि, तानि पात्राणि वयं पश्यामः। तावदेव न, सीतायाः अत्यन्तम् उज्ज्वला शक्तिः या आसीत्, सा शक्तिः रावणेन सह सम्भाषणकाले विज्ञायते। एतत् सर्वमपि सौक्ष्म्यं वयं रामायणस्य अरण्यकाण्डे द्रष्टुं शक्नुमः। इतः परं भवतां पारायणे अरण्यकाण्डस्य पर्यायः इति हेतोः भवन्तः सर्वेपि अत्यन्तं समुत्सुकाः सन्ति। मया अरण्यकाण्डस्य कीदृशाः भागाः पठनीयाः, अरण्यकाण्डे कथम् अरण्यप्रवेशः कथं स्यात् इति भवतां सर्वेषामपि समुत्सुकता स्यात्। प्रथमतः ऋषीणां द्वारा अरण्यकाण्डे प्रवेशो भवति। तत्र अगस्त्यमहर्षिः, सुतीक्ष्णमहर्षिः, एवमेव साक्षात् मोक्षोन्मुखः शरभङ्गमहर्षिः इति स्यात्। एतेषां सर्वेषां महर्षीणामेव आदौ समुपस्थानम् अरण्यकाण्डे वाल्मीकिना व्यवस्थापितम्। एवम् अत्र आदौ प्रवेशकाले एव विराधस्यापि प्रसङ्गः समुद्भवति। विराधस्य प्रसङ्गः रामलक्ष्मणाभ्याम् अत्यन्तं सम्यक् सुचारु सम्मुखीकृतः, सीता ततः परिरक्षिता, अनन्तरं तैः प्रवृत्तम्। नवमे सर्गे कश्चन सुन्दरः सन्दर्भः वाल्मीकिना परिकल्पितः। सीतायाः वैशिष्ट्यम् आहत्य रामं प्रति सीतायाः निवेदनं तत्र वर्तते। निवेदनम् एतदेव, आहत्य क्षत्रियाणां त्रिधा दोषाः भवितुमर्हन्ति, परन्तु रामचन्द्रेण सता भवता कथं वर्तितव्यम् इति विषये, तृतीयदोषविषये, आयुधं यदा अस्माकं हस्तगतं भवति विना वैरञ्च रौद्रता इत्येव स्थितिः भवति, तादृशसन्दर्भे कथं वर्तितव्यम् एतत् सर्वं सा निरूपयति। देशधर्मस्तु पूज्यतामिति अत्यन्तं महनीया उक्तिः तत्रैव सीतया प्रतिपादिता। धर्मसौक्ष्म्याणि सीतया तत्र प्रतिपादितानि सन्ति, तत्सर्वं विज्ञातुं शक्नुमः। अनन्तरं तत्र रामायणस्य अत्यन्तं वैशिष्ट्यं नाम ऋतूनां वर्णनं। नानाकाण्डेषु ऋतूनां वर्णनानि विभक्तानि। अत्र अरण्यकाण्डे ऋतूनां वर्णनेषु हेमन्त ऋतोः वर्णनम् अस्माभिः दृश्यते। एवम् अग्रे च तदनन्तरमेव शूर्पणखायाः समागमः। तत्र अत्यन्तं कुपितस्य लक्ष्मणस्य साक्षात् तत्र कुपितेन लक्ष्मणेन शूर्पणखायाः नासाच्छेदः क्रियते, सः प्रसङ्गः स्यात्। अनन्तरं तत्र
अग्रे घोरः कश्चन समरः तत्र जातः। तत्र खरदूषणादीनां त्रिशिरस अपि तत्र वधः कृतः अस्ति। 14,000 राक्षससंहारः एकेन रामेण तत्र कृतः अस्ति। मायायुद्धं कीदृशं भवति इति यदि भवन्तः द्रष्टुमिच्छन्ति अवश्यम् अरण्यकाण्डे अस्माभिः द्रष्टव्यम्। समग्रे अपि रामायणे आलिङ्गनद्वयम् अत्यन्तं विशिष्टम्। एकम् आलिङ्गनं श्रीरामचन्द्रेण आलिङ्गनद्वयम् अत्यन्तं विशिष्टम्। एकं तु आलिङ्गनं मातुः सीतया मात्रा सीतया सह आलिङ्गनं, द्वितीयं च आलिङ्गनं तत्र हनुमता सह आलिङ्गनं। तच्च युद्धकाण्डे भवति प्रथमे सर्गे। अत्र त्रिंशे सर्गे अरण्यकाण्डे 1,40 श्लोके मात्रा सीतया सह यद् आलिङ्गनं तद् अत्यन्तं महिष्टम्, अत्यन्तं प्रेम्णा तद् आलिङ्गनं तत्र प्रवृत्तम्। अत्यन्तं घोरं युद्धं तस्मिन्नेव क्षणे रामेण जितमासीत्। तस्मिन् सन्दर्भे अभयदायकेन रामेण सह मातुः सीतायाः आलिङ्गनं भवति। इतोपि अग्रे दृष्टं चेत् सीतापहारसन्दर्भः। तत्र सीतापहारसन्दर्भे पूर्वम् अस्माभिः लक्ष्मणरेखा इति अन्यत्र पठ्यते, परन्तु तस्मिन् सन्दर्भे वियुक्तः रामः जातः, दूरं गतः मृगम् आश्रित्य तत्र सः प्रवृत्तः आसीत्। तदनन्तरं लक्ष्मणः सर्वात्मना निराकरोति। रामः केनचिदपि अन्यथा कर्तुं न शक्यः, अतः नाहं गमिष्यामि, मातुः तव रक्षणमेव मम कार्यमिति यद्यपि लक्ष्मणेन निवेदितं, परन्तु सीता तु तत्र नाङ्ग्यकार्षीत्। रामप्रेमवशात् अत्यन्तं भर्त्सनानि सा अकार्षीत्। तदा वनदेवताभ्यः लक्ष्मणः सीतां परिसमर्प्य ततः गच्छति। सः प्रसङ्गः अत्यन्तं सुन्दरः। एवमेव इतः परं मम साम्राज्ये पट्टमहिषी भव इति सीतां रावणः अजुहवत्। तस्मिन् सन्दर्भे अत्यन्तं कुपितायाः सीतायाः पातिव्रत्य अग्निना पूर्णायाः सीतायाः वचनानि यानि निस्सारितानि, तानि वचनानि अत्यन्तम् उज्ज्वलानि, स्त्रीसङ्कुलस्यैव साम्प्रतमपि भूषायमानानि तानि वचनानि भवन्ति। तादृशः प्रसङ्गः अवश्यम् अस्माभिः आस्वादनीयः। एवमेव अग्रे परिशीलितं चेत् जटायुषः सीतामातुः रक्षणार्थं यद्युद्धं प्रवर्तितं तद् युद्धम् अत्यन्तं महनीयं। तदपि युद्धम् अवश्यम् अस्माभिः द्रष्टव्यं। तस्मिन् काले जटायुषः सूक्ष्मज्ञानानि कानि आसन्, तस्य जटायुषः अन्तिमवाचिकं साहाय्यं सः कर्तुं कथं प्रवृत्तः आसीत्, तदर्थं प्राणधारणं कथं कृतवान्। आहत्य अत्र अरण्यकाण्डे रामस्य विलापः, सुन्दरकाण्डे सीतायाः विलापः अवश्यम् अस्माभिः द्रष्टव्यः। अत्र च रामस्य विलापः क्रोधावस्थातां गतः, तदनन्तरं समग्र भूमण्डलमेव नाशयिष्यामि इति प्रवृत्तस्य रामस्य शमनं, तस्य शान्तिसम्पादनं लक्ष्मणेन कथं कारं कृतम् इति अस्माभिः विलोकितुं शक्यते। अन्ततो गत्वा अन्ते कबन्धस्य एवमेव मतङ्गमहर्षेः आश्रमे विद्यमानायाः शबर्याः एतेषां सर्वेषामपि जटायुषः च गतिः कथं कल्पिता रामेण इति अस्माभिः द्रष्टुं शक्यते। एवं बहुधा स्वरसस्थानानि तत्र वाल्मीकिरामायणे अरण्यकाण्डे समायातानि सन्ति। आहत्य रामो विग्रहवान् धर्मः इति किञ्चन वाक्यं यदि अत्यन्तं प्रसिद्धं भवद्भिः विलोकितं विश्रुतं स्यात्, तर्हि निश्चयेन तद्वाक्यम् अरण्यकाण्डे एव विद्यमानं राक्षसेन मारीचेन तद्वाक्यमुक्तं। परन्तु तद्वाक्यकथनकाले मारीचस्य हृदयतः सर्वात्मना राक्षसत्वं गतमासीत्। सः तावता किञ्चिदिव तपस्वित्वमेव प्राप्तवान् आसीत्। यतः परन्तु तस्य राक्षसत्वं तु बालकाण्डे आसीत्। आहत्य रामबाणरुचिं दृष्टवता तेन आहत्य रामभावः पूजितः सम्पूजितः, अतः तेन विज्ञातं रामो विग्रहवान् धर्मः इति। सीतापहरणतः आरभ्य बहुधा मुख्याः प्रसङ्गाः इतः एव समुद्भवन्ति इति हेतोः अरण्यकाण्डम् अवश्यम् अस्माभिः सर्वात्मना सूक्ष्मतया च परिशीलनीयं। तावदेव भवद्भिः सर्वैः अपि अग्रे करिष्यते। वयं सर्वेपि समुत्सुकाः स्मः अरण्यकाण्डे प्रवेशं विधातुं। सर्वेभ्यः अपि अरण्यकाण्डप्रवेशाय अत्यन्तं प्रीत्या सुस्वागतं वयं व्याहरामः। रामो विग्रहवान् धर्मः इत्येव वयमग्रे द्रक्ष्यामः। अरण्यं तस्य धर्मपरिपालनम्, रामायणञ्च धर्मपरिपालनम् इतः वयं द्रष्टुं शक्ष्यामः। नमो नमः। भवताम् इतोपि अग्रे विद्यमानं सद्यः प्रवर्तमानं पारायणञ्च निर्विघ्नं प्रवर्ततामिति वयम् आशास्महे। जयतु रामायणम्।